श्रीमद् रामायणे सुन्दरकाण्डे 50 सर्गः। तम् उद्वीक्ष्य महाबाहुः पिङ्गाक्षं पुरतस्थितं रोषेण महदाविष्टो रावणो लोकरावणः। शङ्काहतात्मा दद्यौ स कपीन्द्रं तेजसावृतं किमेष भगवानन्दी भवेत् साक्षादिहागतः। येन शप्तोऽस्मि कैलासे मया सञ्चालिते पुरा सोऽयं वानरमूर्तिः स्यात् किं स्विद्बाणोऽपि वासुरः। सा राजा रोषतां राक्षः प्रहस्तं मन्त्रिसत्तमं कालयुक्तम् उवाचेदं वचो विपुलमत्तवत्। दुरात्मा पृच्छताम् एष कुतः किं वास्य कारणं वनभङ्गे च को स्यातो राक्षसीनां च दर्जने। मत्पुरीम् अप्रदृश्यां वा आगमने किं प्रयोजनम् आयोधने वा किं कार्यं पृच्छतामेष दुर्मतिः। रावणस्य वचः श्रुत्वा प्रहस्तो वाक्यमब्रवीत् समाश्वसिः भद्रं ते न भीक्कार्या त्वया कपे। यदि तावत् त्वमिन्द्रेण प्रेषितो रावणालयं तत्त्वमाख्याहि मा भूत्ते भयं वानरमोक्षसे। यदि वैश्रवणस्य त्वं यमस्य वरुणस्य वा चाररूपमिदं कृत्वा प्रविष्टो न पुरीमिमां विष्णुना प्रेषितो वापि दूतो विजयकाङ्क्षिणा न हि ते वानरं तेजो रूपमात्रं तु वानरम्। तत्पद कथयस्वाद्य ततो वानरमोक्षसे। अनृतं वदतश्चापि दुर्लभं तव जीवितम् अथवा यन्निमित्तं ते प्रवेशो रावणालये। एवमुक्तो हरिवरः तदा रक्षो गणेश्वरम् अब्रवीन्नास्मि शक्रस्य यमस्य वरुणस्य वा धनदेन न मे सख्यं विष्णुना नास्मि चोदितः। जातिरेव मम त्वेषा वानरोऽहं निगागतः। दर्शने राक्षसेन्द्रस्य दुर्लभे तदिदं मया वनं राक्षसराजस्य दर्शनात् ते विनाशितं। ततस्ते राक्षसा प्राप्ता बलिनो युद्धकाङ्क्षिणः रक्षणार्थं तु देहस्य प्रतियुद्धा मया रणे। अस्त्रपाशैर्न शक्योऽहं बन्धुं देवासुरैरपि पितामहादेववरो ममापेशोऽप्युपागतः। राजानं द्रष्टुकामेन मयास्त्रम् अनुवर्तितं विमुक्तो ह्यहमस्त्रेण राक्षसैस्त्वभिपीडितः। केनचित् राजकार्येण सम्प्राप्तोऽस्मि तवान्तिकं दूतोऽहमिति विज्ञेयो राघवस्यामि दौजसः। श्रूयतां चापि वचनं मम पद्यमिदं प्रभो। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 50 सर्गः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।